गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विघ्नेश्वराय नमः ॐ द्वैमातुराय नमः ॐ द्विमुखाय नमः ॐ प्रमुखाय नमः ॐ सुमुखाय नमः ॐ कृतिने नमः ॐ सुप्रदीप्ताय नमः ॐ सुखनिधय नमः ॐ सुराध्यक्ष्याय नमः ॐ सुरारिज्ञाय नमः ॐ महागणपतय नमः ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्भाय नमः ॐ लम्बजटराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ प्रथमाय नमः ॐ प्राज्ञाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियायाय नमः ॐ विज्ञकार्थै नमः ॐ विज्ञहंत्रै नमः ॐ विश्वनेत्रे नमः ॐ विराटत्पतये नमः ॐ श्रीपतये नमः वाक्पदयै नमः ॐ शृङ्गारिण नमः ॐ आश्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शीघ्रकारिणै नमः ॐ शाश्वताय नमः ॐ बाल्वान्विताय नमः ॐ बल और दत्ता यन्मा हां होम वक्तनी दया यन्मा हां होम भाव गम्या यन्मा हां होम भावात्मजा यन्मा हां होम अग्रगामीने सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकर्त्रे नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्द य नमः प्रभवे नमः कुमारगुरवे नमः कान्तिमतय नमः कान्तिमतये नमः कामिने नमः कपिस्थबलप्रियाय नमः ब्रह्मचारिणै नमः ॐ ब्रह्मरूपिणै नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणै नमः ॐ मङ्गलासुस्वराय नमः ॐ प्रमदाय नमः ॐ ज्यायसे नमः ॐ यक्षकिन्निरसेविताय नमः ॐ गङ्गासुदाय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ परस्मै नमः ॐ ज्योतिषे नमः ॐ अक्रान्तपदनिष्प्रभै नमः ॐ अभिष्टवरदाय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्तरूपाय नमः ॐ पुराणपुरुषाय नमः ॐ पूर्णे नमः ॐ पुष्कोचि नम ओं अग्रगण्याय नम ओं अग्रपूजा नम ओं अतराक्रमा नम ओं सत्यधर्मिने धर्म नम सख्य नम ओं सारा नम ओं सरसाबुनिद नम महेशाय नमः ॐ विषधाङ्गाय नमः मणिकिङ्खिणीमेखलाय नमः समस्तदेवतामूर्तये नमः सहिष्णवे नमः ॐ ब्रह्मविद्यानिधानभवै नमः ॐ जिष्णुवै नमः विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जीवतामन्मधाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ सततोस्तताय नमः ॐ विश्वदृश्यै नमः ॐ विश्वरक्षाविधानकृतये नमः कल्याण गुरुवे नमः ॐ उन्मत्तवेशाय नमः ॐ परजये नमः ॐ समस्त जगदाधारय नमः ॐ सर्वेश्वर्यप्रदाय नमः ॐ श्री विनायकाय नमः इति श्री विनायक सतनामावली tâm phù nâng